पंचतंत्र नीति श्लोका प्राप्त लभते मनुष्यो देवो पितम लंघयितुम न शक्तः तस्मान् न न विस्मयो मे यदस्मदीयं न तत् परेषां मित्रसंप्राप्तिः कुलञ्च शीलञ्च सनाधताञ्च विद्याञ्च वितं वपूर्वयश्च एतान् गुणान् सप्त परीक्ष्य देया कन्याबुधैः शेषमचिन्तनीयं काकोलोकीयम् वरं वरयते कन्या माता वित्तं पिता श्रुतं बान्धवाः कुलमिच्छन्ति मिष्टान्नमितरे जनाः संतापयन्ति कमपद्य भुजं रोगा दुर्मंत्रिणं कमुपयान्ति ननीति दोषा कम श्रीर्न दर्पयति कम न निहन्ति कम स्वीकृता न विषया परिपीडयन्ति काको लुब्धस्य नश्यति यशः पिशुनः मैत्री नष्टक्रियस्य कुलम् अर्थपरस्य धर्मः विद्याफलं यशिनिनः कृपणस्य सौख्यं राज्यं प्रमत्तसचिवस्य नराधिपस्य काकोलोकीयम् त्यागिनिशूरे विदुषि च संसर्गरुचिर्जनो गुणी भवति गुणवति धनं धनात् श्रीः श्रीमत्याज ततो राज्यं काकोलोकीयम् अनिश्चितैरध्यवसायभीरुभिः भी, पदे पदे दोषशतानुदर्शिभिः फलैर्विसंवादमुपागता गिरः प्रयान्ति लोके परिहासवस्तुतां काको लोकीयम् गुणेषु रागो व्यसनेश्वनादरो रतिः सुभृत्येषु च यस्य भूपतेः चिरं स भुङ्क्ते चलचामरांशुकां सितातपत्राभरणां नृपश्रियम् राजा घृृृृणी ब्राह्मण सर्वक्षी स्त्री चात्रुष्टमतीसहाय प्रेश्यपोधी प्रमादी त्याज अमी दयालु राजो ప్రతికూల ఆచరణం గల అనుచరుడు ప్రమాది అధ్యక్షుడు ఉపకారం తెలుసుకోలేనివాడు వీరు త్యక్తవ్యులు మిత్రద్రోహీకృతయ్వాసఘాతరకం యాంతివ్ర దివాకర మిత్రభేదం